रमेश मामा कलेक्शन्स्। ललितोपाख्याने श्रीललिता अष्टोत्तरशतम्। अस्य श्रीललिता अष्टोत्तरशतस्तोत्रमाला महामन्त्रस्य श्रीहयग्रीवाय ऋषये नमः। अनुष्टुभे छन्दसे नमः। श्रीललिताम्बिकायै देवतायै नमः। करषडङ्गन्यासः। ऐं ह्रीं श्रीं क लह्रीं अङ्गुष्ठाभ्यां नमः। ऐं ह्रीं श्रीं हसकहलह्रीं तर्जनीभ्यां स्वाहा। ऐं ह्रीं श्रीं सकलह्रीं मध्यमाभ्यां वषट्। ऐं ह्रीं श्रीं क लह्रीं अनामिकाभ्यां हुम्। ऐं ह्रीं श्रीं हसकहलह्रीं कनिष्ठिकाभ्यां वौषट्। ऐं ह्रीं श्रीं सकलह्रीं करतलकरपृष्ठाभ्यां फट्। ऐं ह्रीं श्रीं क लह्रीं हृदयाय नमः। ऐं ह्रीं श्रीं हसकहलह्रीं शिरसे स्वाहा। ऐं ह्रीं श्रीं सकलह्रीं शिखायै वषट्। ऐं ह्रीं श्रीं क लह्रीं कवचाय हुम्। ऐं ह्रीं श्रीं हसकहलह्रीं नेत्रत्रयाय वौषट्। ऐं ह्रीं श्रीं सकलह्रीं अस्त्राय फट्। ध्यानं बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशधनुर्बाणं धारयन्तीं शिवां भजे। पञ्चपूजा। लं पृथिव्यात्मिकायै गन्धं कल्पयामि नमः। हं आकाशात्मिकायै पुष्पं कल्पयामि नमः। यं वायुवात्मिकायै धूपं कल्पयामि नमः। रं वह्न्यात्मिकायै दीपं कल्पयामि नमः। वं अमृतात्मिकायै नैवेद्यं कल्पयामि नमः। सं सर्वात्मिकायै ताम्बूलादिसर्वोपचारान् कल्पयामि नमः। ऐं ह्रीं श्रीं शिवप्रियायै नमः। ऐं ह्रीं
श्रीं शिवाराध्यायै नमः। ऐं ह्रीं श्रीं शिवेष्टदायै नमः। ऐं ह्रीं श्रीं शिवकोमलायै नमः। ऐं ह्रीं श्रीं शिवोत्सवायै नमः। ऐं ह्रीं श्रीं शिवरसायै नमः। ऐं ह्रीं श्रीं शिवदिव्यशिखामणये नमः। ऐं ह्रीं श्रीं शिवपूर्णायै नमः। ऐं ह्रीं श्रीं शिवघनायै नमः। ऐं ह्रीं श्रीं शिवस्थायै नमः। ऐं ह्रीं श्रीं शिववल्लभायै नमः। ऐं ह्रीं श्रीं शिव अभिन्नायै नमः। ऐं ह्रीं श्रीं शिव अर्धाङ्ग्यै नमः। ऐं ह्रीं श्रीं शिव अधीनायै नमः। ऐं ह्रीं श्रीं शिवङ्कर्यै नमः। ऐं ह्रीं श्रीं शिवनामजपासक्तायै नमः। ऐं ह्रीं श्रीं शिवसान्निध्यकारिण्यै नमः। ऐं ह्रीं श्रीं शिवशक्तये नमः। ऐं ह्रीं श्रीं शिव अध्यक्षायै नमः। ऐं ह्रीं श्रीं शिवकामेश्वर्यै नमः। ऐं ह्रीं श्रीं शिवायै नमः। ऐं ह्रीं श्रीं शिवयोगीश्वरी देव्यै नमः। ऐं ह्रीं श्रीं शिव आज्ञावशवर्तिन्यै नमः। ऐं ह्रीं श्रीं शिवविद्यादिनिपुणायै नमः। ऐं ह्रीं श्रीं शिवपञ्चाक्षरप्रियायै नमः। ऐं ह्रीं श्रीं शिवसौभाग्यसम्पन्नायै नमः। ऐं ह्रीं श्रीं शिवकैङ्कर्यकारिण्यै नमः। ऐं ह्रीं श्रीं शिव अङ्कस्थायै नमः। ऐं ह्रीं श्रीं शिव आसक्तायै नमः। ऐं ह्रीं
श्रीं शिवकैवल्यदायिन्यै नमः। ऐं ह्रीं श्रीं शिवक्रीडायै नमः। ऐं ह्रीं श्रीं शिवनिधये नमः। ऐं ह्रीं श्रीं शिव आश्रयसमन्वितायै नमः। ऐं ह्रीं श्रीं शिवलीलायै नमः। ऐं ह्रीं श्रीं शिवकलायै नमः। ऐं ह्रीं श्रीं शिवकान्तायै नमः। ऐं ह्रीं श्रीं शिवप्रदायै नमः। ऐं ह्रीं श्रीं शिवश्रीललितादेव्यै नमः। ऐं ह्रीं श्रीं शिवस्य नयनामृतायै नमः। ऐं ह्रीं श्रीं शिवचिन्तामणिपदायै नमः। ऐं ह्रीं श्रीं शिवस्य हृदयोज्ज्वलायै नमः। ऐं ह्रीं श्रीं शिवोत्तमायै नमः। ऐं ह्रीं श्रीं शिव आकारायै नमः। ऐं ह्रीं श्रीं शिवकामप्रपूरिण्यै नमः। ऐं ह्रीं श्रीं शिवलिङ्गार्चनपरायै नमः। ऐं ह्रीं श्रीं शिव आलिङ्गनकौतुक्यै नमः। ऐं ह्रीं श्रीं शिव आलोकनसन्तुष्टायै नमः। ऐं ह्रीं श्रीं शिवलोकनिवासिन्यै नमः। ऐं ह्रीं श्रीं शिवकैलासनगरस्वामिन्यै नमः। ऐं ह्रीं श्रीं शिवरञ्जन्यै नमः। ऐं ह्रीं श्रीं शिवस्याहोपुरुषिकायै नमः। ऐं ह्रीं श्रीं शिवसङ्कल्पपूरकायै नमः। ऐं ह्रीं श्रीं शिवसौन्दर्यसर्वाङ्ग्यै नमः। ऐं ह्रीं श्रीं शिवसौभाग्यदायिन्यै नमः। ऐं ह्रीं श्रीं शिवशब्दैकनिरतायै नमः। ऐं ह्रीं श्रीं शिवध्यानपरायणायै नमः। ऐं ह्रीं श्रीं
शिवभक्तैकसुलभायै नमः। ऐं ह्रीं श्रीं शिवभक्तजनप्रियायै नमः। ऐं ह्रीं श्रीं शिव अनुग्रहसम्पूर्णायै नमः। ऐं ह्रीं श्रीं शिव आनन्दरसार्णवायै नमः। ऐं ह्रीं श्रीं शिवप्रकाशसन्तुष्टायै नमः। ऐं ह्रीं श्रीं शिवशैलकुमारिकायै नमः। ऐं ह्रीं श्रीं शिव आस्यपङ्कजार्काभायै नमः। ऐं ह्रीं श्रीं शिव अन्तःपुरनिवासिन्यै नमः। ऐं ह्रीं श्रीं शिवजीवधातुकलिकायै नमः। ऐं ह्रीं श्रीं शिवपुण्यपरम्परायै नमः। ऐं ह्रीं श्रीं शिव अक्षमालासन्तृप्तायै नमः। ऐं ह्रीं श्रीं शिवनित्यमनोहरायै नमः। ऐं ह्रीं श्रीं शिवभक्तशिवज्ञानप्रदायै नमः। ऐं ह्रीं श्रीं शिवविलासिन्यै नमः। ऐं ह्रीं श्रीं शिवसम्मोहनकर्यै नमः। ऐं ह्रीं श्रीं शिवसाम्राज्यशालिन्यै नमः। ऐं ह्रीं श्रीं शिवसाक्षाद्ब्रह्मविद्यायै नमः। ऐं ह्रीं श्रीं शिवताण्डवसाक्षिण्यै नमः। ऐं ह्रीं श्रीं शिव आगमार्थतत्त्वज्ञायै नमः। ऐं ह्रीं श्रीं शिवमान्यायै नमः। ऐं ह्रीं श्रीं शिवात्मिकायै नमः। ऐं ह्रीं श्रीं शिवकार्यैकचतुरायै नमः। ऐं ह्रीं श्रीं शिवशास्त्रप्रवर्तिकायै नमः। ऐं ह्रीं श्रीं शिवप्रसादजनन्यै नमः। ऐं ह्रीं श्रीं शिवस्य हितकारिण्यै नमः। ऐं ह्रीं श्रीं शिवोज्ज्वलायै नमः। ऐं ह्रीं श्रीं शिवज्योतिषे नमः। ऐं
ह्रीं श्रीं शिवभोगसुखकर्यै नमः। ऐं ह्रीं श्रीं शिवस्य नित्यतरुण्यै नमः। ऐं ह्रीं श्रीं शिवकल्पकवल्लर्यै नमः। ऐं ह्रीं श्रीं शिवबिल्वार्चनकर्यै नमः। ऐं ह्रीं श्रीं शिवभक्तार्तिभञ्जन्यै नमः। ऐं ह्रीं श्रीं शिव अक्षिकुमुदज्योत्स्नायै नमः। ऐं ह्रीं श्रीं शिवश्रीकरुणाकारायै नमः। ऐं ह्रीं श्रीं शिव आनन्दसुधापूर्णायै नमः। ऐं ह्रीं श्रीं शिवभाग्याब्धिचन्द्रिकायै नमः। ऐं ह्रीं श्रीं शिवशक्त्यैक्यललितायै नमः। ऐं ह्रीं श्रीं शिवक्रीडारसोज्ज्वलायै नमः। ऐं ह्रीं श्रीं शिवप्रेममहारत्नकाठिन्यकलशस्तन्यै नमः। ऐं ह्रीं श्रीं शिवललितालाक्षार्द्रचरणाम्बुजायै नमः। ऐं ह्रीं श्रीं शिवचिन्तैकहरणव्यालोलघनवेणिकायै नमः। ऐं ह्रीं श्रीं शिव अभीष्टप्रदानश्रीकल्पकवल्लरीकराम्बुजायै नमः। ऐं ह्रीं श्रीं शिव इतरमहातापनिर्मूलामृतवर्षिण्यै नमः। ऐं ह्रीं श्रीं शिवयोगीन्द्रदूर्वासमहिम्नस्तुतितोषितायै नमः। ऐं ह्रीं श्रीं शिवसम्पूर्णविमलज्ञानदुग्धाब्धिशायिन्यै नमः। ऐं ह्रीं श्रीं शिवभक्ताग्रगण्येश विष्णुब्रह्मेन्द्रवन्दितायै नमः। ऐं ह्रीं श्रीं शिवमायासमाक्रान्तमहिषासुरमर्दिन्यै नमः। ऐं ह्रीं श्रीं शिवदत्तबलोन्मत्तशुम्भाद्यसुरनाशिन्यै नमः। ऐं ह्रीं श्रीं शिवद्विजार्भकस्तन्यज्ञानक्षीरप्रदायिन्यै नमः। ऐं ह्रीं श्रीं शिव अतिप्रियभक्तादिभृङ्गिरिटिस्तुत्यायै
स्तुतायै नमः। ऐं ह्रीं श्रीं शिव अनलसमुद्भूतभस्मोद्धूलितविग्रहायै नमः। ऐं ह्रीं श्रीं शिवज्ञानाब्धिपारज्ञमहात्रिपुरसुन्दर्यै नमः। इति श्रीललितोपाख्याने स्तोत्रखण्डे हयग्रीव अगस्त्य संवादे श्रीललिता अष्टोत्तरशतं सम्पूर्णम्।